यलिना आगता हाँ किम तस्याः नामधेयम् यलिना वा आम आम यलियना यलिना यस यलिना यलिना यस आगता बहुदिनानन्तरम् हाँ हरे नमः युद्धम समाप्तम वा हाँ नहीं वा नहीं हो वा नहीं वा नहीं वा एतत् अधोभागे करो तो हाँ सेवेंथ श्लोक वर्तते आरम्भतः आरम्भतः यतः अहम् एकवारं पठामि अस्तु श्रुण्वन्तु मुकुन्दमालास्तोत्रं कुलशेखरविरचितं संस्करण अथवा तद्वत् श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति बवलुण्ठन कोविदेति नाथेति नागशयनेति जगन्निवास इत्यालापिनं प्रतिदिनं कुर्मं मुकुन्द जयतु जयतु देवो देवकी नन्दनोयं जयतु जयतु कृष्णो वृष्टिवंशप्रदीपः जयतु जयतु मेघश्यामलः कोमलांगो जयतु जयतु पृथ्वी भारनाशो मुकुन्दः मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरण नयोर्द्वन्द्वमत्वन्द हेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुं रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुं भावे भावे हृदयभवने भावयेयम् भवन्तं नास्था धर्मे नवसुनिचये नैव कामोपभोगे यद्भाव्यं तद्भवतु भगवन् पूर्वकर्मानुरूपम् एतत्प्रार्थ्यं मम बहुमतं जन्मजन्मान्तरेऽपि त्वत्पादाम्बोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम् अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविदौ स्मरणं कुतस्ते अनन्तरम् चिन्तयामि हरिमेव सन्ततम् चिन्तयामि हरिमेव सन्ततम् रन्नराविहरथोद्धता लघौ रन्नराविहरथोद्धता लघौ वृत्तम् पद्मावते रन्नराविहरथोद्धता लघौ रथोद्धता वृत्तम् चिन्तयामि हरिमेव सन्ततम् मन्दहासमुदिताननाम्बुजम् नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितं
नरदादि मुनि वृंद वंदितं चिंतयामि हरिमेव संततम्। रन्नरा विहरथोद्धता लघु रान्नरा रात रात मीन्स रगणात आरंभे रगणः राजभा चिंतया राजभा रान्नरा नसल मीहरि अनंतरम रान्नरा पुनः रगणः राजभा मेवसन मेवसम राज रन्नरा विहरथोद्धता लघु एक लघु अनंतरम गुरु एवं चेत चिंतयामि हरिमेव संततम् मंदहास मुदितानंबुजम् नंदगोपतनयन् परत्वरम् नारदादि मुनि वृंदवंदितम्। इदानीं पुनः भक्तः भगवन्तं स्तौति। भगवन्तं अधिकृत्य भक्तः किं वदति? सः वदति अहं संततं हरिमेव चिंतयामि। निरंतरं संततं नाम निरंतरं निरंतरं अहं हरिमेव चिंतयामि। हरिमेव मनसि चिंतनं करोमि आलोचनं करोमि तस्यैव ध्यानं करोमि यतः सकल शास्त्राणां अध्ययनानन्तरं किं कर्तव्यम् इति प्रश्नं करोति परीक्षित राजा भागवते। तदानीं शुकाचार्यः वदति व्याकरणशास्त्रं समग्रतया अधीतं भवतु नाम तर्कशास्त्रं हा भवतु नाम अधीतं वेदान्तशास्त्रं जटिलं वेदान्तशास्त्रं सर्वं अधीतं वा हा अधीतम्। अनन्तरं किं करणीयम्? अनन्तरं किं करणीयम् इति अत्यन्तं सुन्दरतया भागवते वर्णितम् अस्ति। एतत् सर्वानन्तरम् अस्माभिः किं करणीयम्? भागवतस्य कथा श्रवणीया निरन्तरं भागवतं श्रोतव्यं तेन अस्माकं मनसि सर्वदा श्रीकृष्णः नर्तनं कुर्यात् अर्थात् अस्माकं हृदये मनसि सर्वदा श्रीकृष्णः तिष्ठेत् तस्य स्मरणं निरन्तरं भवेत्। यदि निरन्तरं भगवत्स्मरणं न भवति तर्हि शास्त्राणाम् अध्ययनेन किं फलम्? किमपि फलं नास्ति। अन्तिमं फलं किम्? अन्तिमतया तदेव उच्यते भागवते। किमुच्यते भागवते? यदि श्रमेव हि केवलं केवलं श्रमः एव भवति शास्त्राणाम् अध्ययनेन। कुतः? भगवच्चिन्तनं न करोति। यदि भगवतः मनसि ध्यानं न भवति तर्हि किं प्रयोजनम् इति वदन्ति। अतः सः अयं भक्तः वदति मम अन्तिमं लक्ष्यं किं मम अन्तिमं प्रयोजनं किं मया किम् अपेक्षितं जीवने इति चेत् अहं वदामि ऐ विल् टेल् द अल्टिमेट् थिङ्ग् विच् वन् विच् ऐ वाण्ट् टु सेक्यूर् इट् विच् ऐ वाण्ट् इट् दट् ईस् चिन्तयामि हरिमेव सन्ततम् आल्वेस् ऐ विल् प्रे अण्ड् ऐ विल् पुट् ध्यान अबौट् हरि हरिमेव चिन्तयामि दट् ईस् द अल्टिमेट् वन्। अतः पद्मावती चिन्तयतु व्याकरणशास्त्रं किञ्चित् पाठितवान् भवतु व्याकरणशास्त्रं वा तर्कशास्त्रं वा
किञ्चिदिव पठनीयं तावता अलं बहु न पठनीयं यदि अस्माकं मनसि यदि एवं इच्छा वर्तते किमिति अहं महान् विद्वान् भवेत् सर्वेषां पुरतः वादं करोमि सर्वान् पराजित्य धनं संपादयामि मम कीर्तिः लोके प्रसृता भवेत् इति यदि इच्छा वर्तते तर्हि बहुशास्त्राणाम् अध्ययनं करणीयं तेन किं भवति शास्त्राणाम् अध्ययनेन अस्माकं मनसि विचित्ररूपेण अहंकारः स्थानं प्राप्नोति मत्समानः को वर्तते एतद् पद्मावति एतद् वारं वारं चिन्तयतु त्रिविक्रमः चैतन्यमहाप्रभुः आसीत् ज्ञातं वा चैतन्यमहाप्रभुः चैतन्यमहाप्रभुः पूर्वं महातार्किकः तत्समानतार्कशास्त्रनिपुणः भारतदेशे किं जगति यः कोऽपि नासीत् तादृश महान् तार्किकपण्डितः कः चैतन्यमहाप्रभुः किं कृतवान् बहु ग्रन्थमपि लिखितं तेन किं कृतवान् चैतन्यमहाप्रभुः तत्सर्वं स्वीकृत्य गङ्गामध्ये प्रक्षिप्तवान् सर्वं प्रक्षिप्य श्रीकृष्णस्य पादारविन्दं स्वीकृतवान् एवञ्च किं वदति चैतन्यमहाप्रभु शास्त्रम् आवश्यकं न अनावश्यकम् इति न अहं वदामि किञ्चित् अवगमनार्थं भागवतस्य अवगमनार्थं विशेषरूपेण तत्र विद्यमानस्य अर्थस्य ज्ञापनार्थं बोधनार्थं मननार्थम् अस्माकं शास्त्रम् आवश्यकं भवति तावदेव यदि यः कोऽपि प्रश्नं करोति तर्हि समीचीनतया तस्य उत्तरं दातुं किञ्चित् शास्त्रम् अस्माकम् आवश्यकं भवति परन्तु यदि अस्माकं पूर्णं जीवनं शास्त्रार्थमेव यदि समर्पणं भवति तर्हि इदं जीवनं व्यर्थं भविष्यति अतः अयं भक्तः वदति हरिमेव सन्ततम् अहं चिन्तयामि अन्यत् किमपि न करोमि अहं हरिमेव निरन्तरम् अहं चिन्तनं करोमि किं कस्य चिन्तनं कं चिन्तयामि अहं पद्मावती अन्यत्र गतवती त्रिविक्रमः कं चिन्तयामि अहं नन्दगोपतनयं न नैव एवं तत् हरिमेव अहं चिन्तयामि कीदृशं हरिम् मन्दहासं सर्वदा करोति श्रीकृष्णः यत्र कुत्रापि मूर्तिं पश्यतु इदानीमपि श्रीकृष्णस्य विग्रहं पश्यतु श्रीकृष्णस्य विग्रहे तन्न मुखे सर्वदा मन्दहासः भवति श्रीकृष्णस्य मुखे कदापि कोपः न भवति सर्वदा मन्दहासः एवं किल यतः अर्जुनः अतिदुःखमनुभूय विषादेन स्वशस्त्रं परित्यक्तवान् रणभूमौ तदानीं किं कृतवान् श्रीकृष्णः तमुवाच हृषीकेशः प्रहसन्निव भारत तदेव प्रहसन्निव भारत अत्यन्तं मन्दहासं कृत्वा श्रीकृष्णः अर्जुनं प्रति बोधितवान् एवं चेत् सर्वदा श्रीकृष्णस्य मुखे मन्दहासः भवति तदेव उच्यते मन्दहासमुदिताननाम्बुजं मन्दहासेन अत्यन्तं मन्दहासमुदित आननाम्बुजं मुदितं नाम मोदयुक्तं सन्तोषयुक्तं भवति किम् अम्बुजं नाम कमलं कीदृशं कमलम् आननमेव अम्बुजम् आननाम्बुजं तस्य मुखमेव अम्बुजमिव वर्तते
अतः आननाम्बुजं तत् किं कथम् अस्ति मुदितम् अस्ति सन्तोषभरितम् अस्ति सन्तोषभरितम् अस्ति इति कथं ज्ञायते मन्दहासं करोति अतः मन्दहासेन मुदित आननाम्बुजं हरिम् एव अहं सन्ततं चिन्तयामि इति वदति सः कः सः हरिः इति चेत् नन्दगोपतनयम् नन्दगोपस्य अयं तनयः पुत्रः तम् अनुक्षणं सः भक्तः वदति भोः यशोदापि एवमेव चिन्तितवती किमिति हे अयं मत्पुत्रः इत्येव श्रीकृष्णः मम सुतः इति ज्ञातवती तथा न परात्परम् परात्परम् अत्यंत उत्कृष्टम् उत्कृष्टादपि उत्कृष्टम् परमोत्तमम् सर्वोत्तमः कः कृष्णः अतः परात्परम् नन्दगोपतनयम् अहम् हरिमेव सन्ततम् मन्दहासमुदितानाम्बुजम् हरिमेव अहम् चिन्तयामि इति वदति अनन्तरम् वदति अहम् हरिमेव चिन्तयामि अत्र विशेषो नास्ति कुतः विशेषो नास्ति के हरेः अभिवन्दनं के कुर्वन्ति अहं पुनः मानवः मनुष्यः अहं हरिमेव चिन्तयामि भवतु नाम परन्तु नारदादिमहर्षयः सन्ति ते अपरोक्षज्ञानिनः भगवतः चरणारविन्दं सर्वदा पश्यन्ति के नारदादयः मुनयः ते किं कुर्वन्ति सर्वदा तेपि भगवन्तं कृष्णं प्रति वन्दनमेव विधास्यन्ति सर्वदा नमस्कुर्वन्ति यदा कृष्णः उपलभ्यते अनुक्षणं नमस्कारं कुर्वन्ति अभिवन्दनं कुर्वन्ति स्तुवन्ति शंसन्ति प्रशंसन्ति श्लाघयन्ति कीर्तयन्ति वर्णयन्ति कथयन्ति तद्गुणान् अतः तादृशं हरिः तादृशं हरिमेव अहं चिन्तयामि अतः अत्र मम अहंकारो नास्ति ते नारदादयः अपि श्रीकृष्णस्य पुरतः आगत्य तेऽपि वन्दनं कुर्वन्ति मम मनसि सः हरिः सर्वदा भवेत् इति दृष्ट्या अहमपि चिन्तयामि इति भक्तः भगवन्तम् उद्दिश्य वदति चिन्तयामि हरिमेव सन्ततं मन्दहासमुदितानाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम् इदानीम् आकाङ्क्षा कर्मः चिन्तयामि एलिना वाट् इस् द वर्ब् हियर् विच् इस् द वर्ब् चिन्तयामि चिन्तयामि कः चिन्तयति पद्मावती प्रश्नः कथं भवति कः चिन्तयति कः चिन्तयति प्रश्नः कः चिन्तयामि इति न वक्तव्यं कः चिन्तयति उत्तरं किम् अहम् अहम् इति सर्वत्रापि न भवति अहं चिन्तयामि अहं कं चिन्तयामि सूक्ष्मरूपे अहं वर्तते सूक्ष्मरूपे अहं वर्तते नैव तथा न सूक्ष्मरूपेण इति नास्ति यत्र कुत्रापि उत्तमपुरुषप्रयोगः क्रियते तत्र साक्षात् अहम् इति अनुवर्तते एवं तथा तथा नियमो वर्तते भवति अस्ति विद्यते इत्यादीनामपि अस्माभिः कण्ठरवेण वक्तव्यम् इति नास्ति नियमः भवति अस्ति साक्षात् तत् अनुवर्तनं भवति इत्येव वर्तते न्यायः अतः अत्रापि तथैव इदानीं वदतु अहं कं चिन्तयामि
हरिम कम चिंतयामि इति न कथम पद्मावती I don't know. Kam chintayami, why is it not proper? Kam dvitiya. Aham. Aham kada chintayami? Taddu samichin, taddu samichin. Aham kameva chintayami. Kameva. Harimeva chintayami. Tatra evakarasya bahut atparyam vartate. Anya devam nasmarami, nachintayami. अवधारणार्थे हाँ अवधारणार्थे यवकारः वर्तते अन्ययोग व्यवच्छेदे अवधारणे यवकार प्रयुज्यते अतः अत्र हरिमेव अहम् चिन्तयामि अन्यम् न चिन्तयामि इति आळ्वार् महोदयः सः कुलशेखर महाभागः हरिं विहाय अन्यम् न चिन्तयति अतः हरिमेव चिन्तयामि कदा कदा चिन्तयामि हरिमेव संततम संततम समीचीनम अनंतरम अनंतरम कथम प्रश्नः भवति शीघ्रं वदतु कीदृशम वेरी गुड कीदृशम हरिम एव अहम संततम चिन्तयामि उत्तरम मंद खास मुदितान नंबुजाम समीचीनम अनंतरम एव पुनः कीदृशम पुनः कीदृशम नंदगोपतनयम नंदगोपतनयम पुनः कीदृशम पुनः कीदृशं परात्परं समीचीनं पुनः कीदृशं नान नारदादि मुनि वृन्दवन्दितम् यस समीचीनं एवं च विशेषणानि एव एवं सर्वमपि तत्र हरेः एव विशेषणानि सन्ति हरेः एव विशेषणानि एवं अनेन किमुच्यते अयं भक्तः वदति जगति यद्यद् वर्तते तत्सर्वमपि हरिसम्बद्धमेव भवति अतः सर्वमपि अत्र हरेः एव विशेषणानि सर्वाण्यपि पदानि सर्वं भगवदधीनं विशेषणं नाम किं पद्मावती व्हाट इज द मीनिंग ऑफ विशेषण adjective english yes that is in english that is in english visheshanam nama kim nama visheshanam nama upasarjanam hari atra hari shabdah mukhyataya prayuktah tasya upasarjani bhutam visheshani bhutam upasarjani bhutam nama apradana bhutam anyat sarvam विशेषणं विशेष्येण बहुलम् इति सूत्रं भवति अनन्तरं किं विशेषणम् उपतर्जनम् इति सूत्रमेव व्याकरणसूत्रमेव तथा वर्तते अतः अन्वयः कथं नारदादिमुनिवृन्दवन्दितं परात्परं नन्दगोपतनीयं मन्दहासमुदिताननाम्बुजं हरिमेव अहं सन्ततं चिन्तयामि वदतु शीघ्रम् नारदादि मुनि वृन्दवन्दितं नन्द गोप तनयं परात्परं मन्दहासमुदिताननाम्बुजं सन्ततां हरिमेव चिन्तयामि एकवारं पद्मावती नारदादि मुनि वृन्दवन्दितं परात्परं नन्द गोप तनयं मन्दहासं मुदितानां भुजं हरिम् एव सततं चिन्तयामि सततम् इति वर्तते सन्ततं सन्ततं यस् सन्ततं यस् पर्याय शब्दः सततं सन्ततम् इति परन्तु वृत्तभङ्गः भवति यदि सततम् इति भवति तर्हि अतः इदानीं त्रिविक्रमः तत्र श्लोकं न पश्यतु पद्मावती श्लोकं न पश्यतु वदतु समीचीनं चिन्तयामि हरिमेव सन्ततं मन्दहासमुदिताननम्बुजं नन्दगोपतनयात् परं परं नारदात् परं वन्दितम्
नंदगोपतनयम् परात्परम् नंदगोपतनय परात्परम् नारदादि मुनि वृंदवन्दितम् समीचीनम् वदतु वदनाति चिन्तयामि हरिमेव सन्ततम् मन्दहास मुदिताननं भुजं नंदगोपतनयम् परात्परम् नारदादि मुनि वृंदवन्दितम् समीचीनम् इलीना आम् चिन्तयामि हरिमेव सन्ततम् मन्दहासमुदिताननं भुजं नन्दगोपतनयं परात्परं नारदादि मुनि वृंदवन्दितम् ए दृष्ट्वा वदति एलिना надо не глядя сказать я же ее первый раз вижу without seeing Elena, without seeing that shloka, you have to tell. По памяти. Попробуйте. Вот это. Чинтаями харимэйва сантатам. Сантатам. Мандахаса. Мудитана нам буджам. Мудитана нам буджам. Нандако гопатанаям паратпарам. नारदादि मुनि वृंद वंदितम् समीचीनम् अत्र विग्रह वाक्यम् चिन्तयामि चिन्तयति चिन्तयतः चिन्तयन्ति चिन्तयामि इति रूपं सिद्ध्यति अनन्तरं उत्तमपुरुषे एकवचने चिन्तयामि इति रूपं अनन्तरं हरिः हरिः हरयः इकारान्त पुल्लिङ्गः हरिशब्दः द्वितीयाय विभक्ति एकवचने हरिम् एव अव्ययम् संततम अव्ययम् मन्दहासमुदिताननाम्बुजम् आननम् आननम् आननमेव अम्बुजम् आननाम्बुजम् मुदितं च तत् आननाम्बुजं च मुदिताननाम्बुजम् मन्दहासेन मुदिताननाम्बुजम् मन्दहासमुदिताननाम्बुजम् मन्दहासेन मुदितं मन्द एवं करो मन्दहासेन मुदितं मन्दहासमुदितम् आननमेव अम्बुजम् आननाम्बुजम् मन्दहासमुदितम् आननाम्बुजम् यस्य सः मन्दहासमुदिताननाम्बुजः तं मन्दहासमुदिताननाम्बुजम् समीचीनं वा कुतः विशेषणं किल यदि यदा विशेषणं भवति तर्हि बहुव्रीहि समासः करणीयः कुत्रापि यदि इदानीं हरिमेव इति वर्तते ज्ञातं वा इदानीम् अधिकज्ञानं हरिमेव अहं चिन्तयामि ज्ञातं वा पद्मावती कथम् अतिसुन्दरम् नैव सुन्दरम् अधिकज्ञानमेव हरिम् अहं चिन्तयामि तत्र हरिम् इत्यस्य विशेषणं किम् अधिकज्ञानम् विग्रहवाक्यं कथं भवति अधिकं ज्ञानं यस्य सः वेरि गुड् देन् हरिः नैव यस्य सः तं नैव नैव यस्य सः अनन्तरं किम् अभूत् वदतु यस्य सः यस्य सः शब्दः कः अधिकं ज्ञानं यस्य सः अधिक ज्ञानं वर्तते न नैव भोः विग्रहवाक्यं नाम अधिकं ज्ञानं यस्य सः अधिकज्ञानः तद् वक्तव्यम् इदानीं वदतु अधिकम् अधिकं ज्ञानं यस्य सः अधिकज्ञानः ज्ञातं वा ज्ञानः इति शब्दः वर्तते वा न वर्तते न वर्तते स नपुंसकलिङ्गे वर्तते किल एवं चेत् अधिकज्ञानः इति उक्तं त्वया अत एव पद्मावती न उक्तवती किमिति नैव समीचीनम् उत्तरं समीचीनं किमिति हरिशब्दः पुल्लिङ्गः
हरिम इति द्वितीया विभक्ति एकवचन मध्ये हरिम इति वर्तते। हरि शब्दः पुल्लिङ्गः अतः हरि शब्दस्य विशेषणं किम् अधिकज्ञानः ज्ञानम् इति अतः अधिकज्ञानः इति भवति। यद्यपि ज्ञानशब्दं ज्ञानशब्दः नपुंसकलिङ्गे वर्तते अतः किम् उक्तम् अधिकं ज्ञानं यस्य सः अधिकज्ञानः तम् अधिकज्ञानं तम् इति वक्तव्यं पद्मावती तम् द्वितीया विभक्ति अधिकज्ञानम् अधिकज्ञानं हरिमेव अहं चिन्तयामि सन्ततम् इति उक्तम्। अनन्तरं नन्दहासमुदितानाम्बुजं तद्वदेव नन्दगोपतनयं नन्दगोपतनयं नन्दगोपस्य तनयः नन्दगोपतनयः तं नन्दगोपतनयं परात्परं परात्परः परः परो पराः परात्परं द्वितीयविभक्ति एकवचनमध्ये परात्परः परात्परम् इति भवति। नारदादिमुनिवृन्दवन्दितं नारदादिमुनिवृन्देन वन्दितं करेक्ट् समीचीनं नारदादिमुनिवृन्दितं समीचीनं तावत्पर्यन्तं वदतु। नारदः आदिः यस्य यस्य येषां वेरि गुड् ते मुनयः अनन्तरं किं सम्पन्नम् इति वक्तव्यं त्वया नारदः आदिः येषां ते नारदादयः वक्तव्यं किं सम्पन्नम् इति नारदः आदिः येषां ते नारदादयः नारदादयश्च ते मुनयश्च नारदादिमुनयः नारदादिमुनीनां वृन्दः नारदादिमुनिवृन्दः नारदादिमुनिवृन्दैः अथवा वृन्देन वन्दितः नारदादिमुनिवृन्दवन्दितः द्वितीयविभक्ति एकवचनं हरिशब्दः पुल्लिङ्गे वर्तते किल पद्मावती ज्ञातं वा? I think so. त्रिविक्रमः ज्ञातं वा? वन्दितम् इत्यत्र वृन्देन वन्दितः कः? हरिः क्तान्त तत्र तृतीय केवलं नैव वृन्देन वन्दितः नारदादिमुनिवृन्दवन्दितः कः? हरिः। तत्र द्वितीयविभक्ति एकवचनं वर्तते अतः अत्रापि तं तर्हि क्तान्त यदि वर्तते तर्हि तृतीया केन भवतु तद्भवतु तद्भवतु वृन्देन वन्दितः इति भवति अथवा वृन्दैः वन्दितः इत्यपि भवति परन्तु वन्दित इति क्तप्रत्ययान्तशब्दः वन्दितः वन्दिता वन्दितम् इति त्रिषु लिङ्गेषु वर्तते अयं शब्दः अतः इदानीं वन्दितः कः? हरिः। शब्दः पुल्लिङ्गः किल अतः चिन्तयामि हरिमेव सन्ततं मन्दहासमृदुसुन्दराननं मन्दहासमुदिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितं रन्नराविहरतोद्धतालघु। अनन्तरं नेक्स्ट् श्लोक करचरणसरोजे कान्तिमन्नेत्रमीने शममुषि भुजवीचि व्याकुले गाधमार्गे हरिसरसि विहा विगाह्यापीय तेजोजलोघं भवमरुपरिखिन्नः क्लेशमद्यत्यजामि ननमयययुतेयं मालिनी भोगि लोकै। 15 अक्षराणि सन्ति पञ्चदश ननमयययुतेयं मालिनी भोगि लोकैः करचरणसरोजे कान्तिमन्नेत्रमीने शममुषिभुजवीचि व्याकुले गाधमर्गे हरिसरसि विगाह्यापीयतेजोजलोगं भवमरुपरिखिन्नः क्लेशमद्यत्यजामि इति भवति। ज्ञातं वा?
ह्यः एव एकं श्लोकं रचितवान्. तत्कृते श्लोकं रचितवान् शिवतीन्द्रतीर्थः इति आसीत् तत्कृते मालिनीछन्दस् मध्ये. ननमयययुतेयं मालिनी भोगिलो भोगः भोगिलोकैः इति वर्तते. भोगः नाम अष्टविधभोगः. लोकः मीन्स् सप्तलोकाः सन्ति. भूः भुवः स्वहः महः जनः तपः सत्यम्. अतः सप्तलोकाः. भोगि मीन्स् अष्टविधभोगः. अतः भोगिलोकैः इति उक्तम्. अतः 8 + 7 = 15. If you want to stop this sloka in studying, that you have to stop in the Ashta Akshara, in the 8th letter. Kara Charana Saroje Kantiman Netramine Shramamushi Bujavichi Vyakule Gadamarge Harisarasi Vigahya Piyate Jojalogam Bhavamarvarikinnaha क्लेशमद्यत्यजामि. नतं वा अत्र यतिः नाम यत्र पदविच्छेदः क्रियते तावदेव. तत्र पदं समाप्तं पूर्णरूपेण पदं तत्रैव समाप्तं भवेत् इति नियमः नास्ति पद्मावती. अतः अत्रापि किमुक्तम् अत्र पश्यतु. हरिसरसिविगाह्य आपीयतेजो जलोगम् इति वर्तते. विगाह्यापीयतेजो जलोगम् भवति. श्रममुषिभुजवीचिव्याकुले गादमार्गे करसरणसरोजे कान्तिमन्नेत्रमीने. इदानीं पदच्छेदः. करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजमुषि भुजवीचिव्याकुले अगाधमार्गे हरिसरसि विगाह्य आपीय तेजोजलोगं भवमरुपरिखिन्नः क्लेशम् अद्य अहं त्यजामि. ज्ञातं वा? हा स्वीकुर्मः. श्रुतं वा? हा वदतु. करचरणसरोजे कान्तिमान् नेत्रमीने श्राममुषि भुजवीचि व्याकुले अगाधमार्गे हरिसरसि विगाह्य आपीय तेजोजलोकं भवमरुपरिखिन्नः क्लेशम् अद्य त्यजामि. शीघ्रं वदतु पद्मावती. करचरणसरोजे कान्तिमान् एकमेव पदं तत् कान्तिमान् नेत्रमीने श्रममुषि भुजवीचि व्याकुले तावत्पर्यन्तं पदं एकमेव. भुजवीचि व्याकुले अगाधमार्गे हरिसरसि विगाह्य आपीय तेजोजलोगं भवमरुपरिखिन्नः क्लेशमद्य त्यजामि. समीचीनम्. करचरणसरोजे कान्तिमन्नेत्रमीने
शममुषिभुजवीचिव्याकुले गाधमर्गे हरिसरसि विगाह्यापीयतेजोजलोघं भवमरुपरि खिन्नः क्लेशमद्य त्यजामि वदतु करचरण सरोचे कंतिमन्नेत्रमीने श्रममुषि भुजवीचि व्याकुले गंधमार्गे नैव अगाधमार्गे अगाध हरिसरसि विहाग्यापीय तेजो जलौघं भवमरुपरि खिन्नः क्लेशमद्यात् वदतु त्रिविक्रमः करचरण सरोजे कांतिमान् नेत्रमीने श्रममुषिभुजे वीचि व्याकुले अगाधमार्गे हरिसरसि विगाह्यापीयते जो जलौघं भवमरुपरि खिन्नः क्लेशमद्य त्यजामि समीचीनं समीचीनम् अतीवसुन्दरं लिखितम् अतीवसुन्दरं लिखितम् अत्र किं कृतवान् इदानीं हरिसरसि इति उक्तं हरिः एव भगवान् हरिः कृष्णः एव सरोवरः सरोवरः मीन्स् ए पाण्ड् तत्र अहं विगाह्य गाहु विलोडने धातुः तत्र अहं स्नानं कृत्वा अहं जलौघं पिबामि आपीय जलसमूहम् आपीय तत्र किं करोमि अद्य क्लेशम् अहं त्यजामि संसारे यः क्लेशः सञ्जातः तत् क्लेशम् अहं त्यजामि अहं दूरीकरोमि कुत्र क्लेशः मम सञ्जातः भवमरुपरिखिन्नः भवः संसारः संसारः एव मरुः मरुः मीन्स् वाट् इस् द सहरा डेजर्ट् डेजर्ट् यस् मरुः मीन्स् डेजर्ट् भवः एव संसारः एव मरुः मरुप्रदेशः ऊषरप्रदेशः इति संस्कृते उच्यते तत्र सस्यानि उक्तानि सस्यानि न आरोहन्ति भवः एव मरुः तत्र मरौ अहं परिखिन्नः नानाविधक्लेशेन अहं परिखेदं दुःखं प्राप्तवान् तादृशः अहम् इदानीं किं करोमि अतः हरिं प्रति गच्छामि तत्र जलं पिबामि अहं कथं जलं पिबामि यथा पद्मावती पिबति तथैव अहं जलं पिबामि इति वदति हरिसरसि हरिः एव सरोवरः ज्ञातं वा तत्र हरिनामकसरोवरे किं भवति तस्य तेजोजलौघं भवति हरेः यः यत् तेजः वर्तते यत् तेजः यः तेजः इति नास्ति ज्ञातं वा पद्मावती कुतः तेजशब्दः नपुंसकलिङ्गे वर्तते तेजः तेजस् यः तेजः इति न वक्तव्यं यत् तेजः यत् ये यानि नपुंसक अतः यत् तेजः इति वक्तव्यं यः तेजः इति न वक्तव्यं विशेषणं यत् अतः सरसी तेजः वर्तते भगवतः यत् तेजः वर्तते तदेव जलौघं जलौघः जलौघं किं तत्तेजः एव जलौघं तत्तेजः एव अहं पिबामि तदेव जलौघं ओघं नाम समूहं
जलवृंदम जल समूहम जल निचयम जल निवहम अहम आपीय सम्यक पानम कृत्वा सम्यक पीत्वा अहम किं करोमि भवमरुपरि किन्नः अहम जनः अहम अयम जनः क्लेशम अद्य त्यजति अहम अद्य मम संसारगत क्लेशम अहम त्यजामि हरिसरसि किं वर्तते अन्यत् किं वर्तते नाम अगाध मार्गे तत्र मार्गः हरिसरसि अगाध मार्गे हरिसरसि मार्गः वर्तते सरोवर मध्ये परंतु अत्यंतम अगाधः वर्तते अगाध मार्गे हरिसरसि तस्य विशेषणम् अनंतरम शममुषि सरोवरे यदि स्नानं भवति अस्माकं तर्हि किं भवति अस्माकं श्रमः मुष्णाति मुष्णाति मुषस्तेये इति धातु अपगच्छति परिहरति अपगच्छति मुषस्तेये धातु अतः श्रमस्य मुषः नाम परिहारः भवति सरोवर स्नानेन परन्तु भक्तस्य अस्य कीदृशः श्रमः संजातः संसारे कश्चन श्रमः क्लेशाख्यः श्रमः संजातः तादृश क्लेशाख्य श्रमस्य अपनोदनार्थं परिहरणार्थं उत्सारणार्थं उत्सादनार्थं छेत्तुं साधारण सरः न आवश्यकं न भवति हरिः एव सरः भवेत् अतः भगवत्समीपे यदि गमनं क्रियते तर्हि अस्माकं श्रमः अपगच्छति कीदृशश्रमः संसाराद् उत्पन्नः अयं श्रमः अपगच्छति भुजवीचि व्याकुले ज्ञातं वा तत्सरोवरे किं वर्तते भुजवीचि व्याकुले भुजः भुजौ भुजाः भुजौ एव अथवा भुजाः एव वीचयः तरङ्गाः एवं भुजानां तरङ्गेण व्याकुलीभूतं किं सरः उल्लोलकल्लोलं भवेत् तत्सरोवर तत्सरः सरोवरं यतः जलं गत्वा अस्माभिः एवं यदि क्रियते तर्हि जलं किं भवति उल्लोलकल्लोलं भवति तद्वदेव भुजवीचिव्याकुले अस्माकं भुजानां एवं भुजवीचयः तेन व्याकुले हरिसरसि तत्र अहं जलं पिबामि तेजोजलौघं पिबामि अनन्तरं किं वर्तते कान्तिमन्नेत्रमीने इति वर्तते अनन्तरं कस्य भुजवीचि व्याकुले हरेः एव तत्र अथवा भक्तानां भुजवीचयः वीचिभिः व्याकुले हरिसरसि तत्र हरिसरसि किं वर्तते तरङ्गाः सन्ति कीदृशतरङ्गाः कथं समुत्पन्नाः तरङ्गाः व्याकुलाः तरङ्गाः तत्र भुजवीचि भुजा नाम एवं क्रमेण नमस्कारादिक्रमेण भुजवीचि वीचिभिः व्याकुले हरिसरसि विशेषेण आकुले नाम युक्ते इत्यर्थः व्याकुले नाम अन्यत् नास्ति विशेषेण आकुले युक्ते हरिसरसि हरिसमीपे सर्वे स्वकीयं करसरोरुहं ते सर्वदा नमस्कुर्वन्ति किल अतः अनन्तरं कान्तिमन्नेत्रमीने अनन्तरं तत्र हरिसरसि किं वर्तते हरेः नेत्रे तत्र वर्तन्ते वर्तेते कथं वर्तते मीने इव विद्यमाने नेत्रे मीनः किं मत्स्यः चञ्चलमत्स्ये इव विद्यमाने हरेः नेत्रे
तत् कथं वर्तते कांतिमन्नेत्रे कांतिमन्नेत्र मीने हरिसरसि अनन्तरं किं करचरण सरोजे तत् सरोवरे किम् अस्ति अन्यत् किम् अस्ति कमलानि सन्ति कीदृशं तत् कमलं हरेहे कर करह करौ अपि सरोजे चरणौ अपि सरोजे अतः मुखम अपि सरोजम सरोजम इति किम सरोजम इति किम सरोजम नाम सरसि जायते इति सरोजम हा कमलम अतः हरेहे करह अपि सरोजम चरणम अपि सरोजम परंतु हरेहे करौ सरोजे चरणौ सरोजे एवं किल तादृश कमलयुक्ते कृष्णाख्य सरसी अहम् विगाह्य विगाह्य इति उक्तम् पश्यतु गाहु विलोडने तत्र अंतः गत्वा अहम् पूर्णरूपेण अंतः गत्वा स्नानं विधाय तेजोजलोघम् आपीय अहम् भवमरुपरिखिन्नः क्लेशं खिन्नस्सन् अहम् क्लेशम् अद्य त्यजामि इति सः भक्तः वदति सञ्जातः अतीव अतीव गंभीरः अर्थः अस्मिन् नैव अत्र अत्र रूपकालङ्कारः इति उच्यते रूपकालङ्कारः हरिः एव सरः हरिसरः तस्मिन् हरिसरसि मुखमेव चन्द्रः मुखचन्द्रः एवं क्रमेण हरिः एव सरः हरिसरः सरः सरसि सरांसि इति शब्दः तस्मिन् सप्तमीविभक्ति मध्ये सरसि इति रूपं भवति सरसि जमनविद्धं शैवलेनापि रम्यं कालिदासः वदति शाकुन्तलनाटके मालिनीवृत्ते सरसि जमनविद्धं शैवलेनापि रम्यम् इति सरसि जमनविद्धं शैवलेनापि रम्यं न च खलु परिभोक्तुं नैव शक्नोमि हातुम् इदमुपनतमेवं रूपमक्लिष्टकान्ति इति सः पञ्चम नाटके पञ्चमाङ्के कालिदासः वदति तत्र अतः तत्र वदति इदमुपन सरसि जमनविद्धं शैवलेनापि रम्यं येन तुषिरहिमवान्तं ये यद्यपि अत्यन्तं सुन्दराः ये भवन्ति अथवा अत्यन्तं सुन्दर्यः ये भवन्ति तेषां वस्त्रेण सौन्दर्यं न अभिवृद्धं गच्छति सहजरूपेण तेषु सौन्दर्यं भवति अतः शकुन्तला आसीत् आश्रममध्ये शकुन्तलया धृतं यद्वस्त्रं वर्तते तत् चीरम् अर्थात् चर्मेण अथवा कृतं तत् वृक्षस्य चर्मेण तत् कृतम् अस्ति अथापि द्रष्टुम् अत्यन्तं सुन्दरी आसीत् शकुन्तला कुतः सा सहजसुन्दरी अतः वस्त्रं सौन्दर्यं न आददाति विशेषरूपेण अतः वदति सरसिजमनमिद्धं शैवलेनापि रम्यं सरसिजं वर्तते कमलं वर्तते कुत्र वर्तते सरोवरे पार्श्वे परितः किं भवति शैवलं भवति पाची भवति कल्मषं भवति परन्तु मध्ये कमलं भवति अत्यन्तं सुन्दरं भवति सरसि जमनविद्धं शैवलेनापि रम्यं प्रथमो इति कश्चन अत्यन्तं प्रसिद्धः अयं श्लोकः वर्तते
तद्वदेव ह्यः अयं श्लोकः मया लिखितः तत्र सुखतीन सुयतीन्द तीर्थ स्वामिनं प्रति अहं मालिनी वृत्ते श्लोकम् एकं रचितवान् श्रावयतु कृपया दश श्लोकाः लिखिताः अयं श्लोकः मया पठितः नास्त इति वर्तते किल नास्त वसुनिचये इति वर्तते किल अत्रैव तत् श्लोकं श्रुत्वा अनुक्षणमेव नास्तास्यासीत् बहुवसुगणे नैव काद्योपभोगे तर्के शास्त्रे जटिल विषये नैव शब्दादितन्त्रे श्रीकृष्णस्यामृतरसकथा आस्वादने मत्तचित्तः नित्यं भव्यं भजति सुखदं राममन्त्रं यतीन्द्रः नाहं सह नाहं कल्पतरुं श्रये हि अमरधेनुं वा न चिन्तामणिं नित्यं श्रीराघवेन्द्रसुतरुं धेनुं भजे सादरं सीतारामतवर्चनं प्रतिदिनं कर्तुं च शक्तिं तर इत्येवं सुयतीन्दतीर्थयतिराट् भक्त्यावादीच्छिरम् भक्त्या अवादीत् चिरम् तत् तत्र बन्धाक्रान्तवृत्ते अभूत् किं वर्तते अश्वदाटी मध्ये सैव श्लोकः धन्यं शमीन्द्रकरजन्यं सदा कलुषशून्यं यतीन्द्रयमिनम् नान्ये रतं पवनमान्यं श्रितं बहुवदान्यं स्तुवन्ति सुजना कोन्योऽस्ति सूर्यकुलजन्यं भजन् निखिलधान्यं त्यजन् वरशुचिः मान्योऽयमार्यगुणसैन्यादिपोऽस्ति तदनन्यं यतिं भजत भोः इति वर्तते तुङ्गोत्तुङ्गतरङ्गरङ्गनटनात् भग्नीकृतास्तीरजाः तत्तुङ्गाजलजालगलितम् मन्त्रालयाख्यं पुरं तत्रे मां जनतां कदाचिदतिपीडार्तां च नष्टां पुनः सन्दृष्टः सुयतीन्दतीर्थमुनिराट् पूर्णं सहायं ददौ सुषमीन्दतीर्थकरपद्मजं गुरुं सुबुधेन्द्रतीर्थवरशिष्यसंपदं पररामपूजनविदौ सदा रतं सुयतीन्दतीर्थगुरुमाश्रये सदा हरये नमः श्रीकृष्णार्पणमस्तु धन्यवादः धन्यवादः अतीव सुन्दरम्